तिपूिता भगवतां नारायणेन स्वयं व्यासेन रचिता सुरानमयिनाभ अद्वैतामृतवर्षिनी भगवती अष्टादृताध्यायिनी अब्या मनसप् ददामि भगवद्गीते मम द्वेषिनीं नमोचुते व्यासवियालमुत्ते कुले न्नपालिजाताय सोत्रमेत्रैव पालये ज्ञानमुद्राय कृष्णाय गीतामृतगृहे नमः सर्वोपनिषदो कामो गोपा गोपालनन्तनः पातो वत्सः सुदीभोता सुप्तगीतां नमः वरुदेव हि पञ्चदानूरमर्दनं देवः परमानन्तं कृष्णं पदे जगड्कुरु भीष्मदोनता जयत्रतजला गातरनीलोपला शल्यग्राहवती कृपेण वहनी कनेन अश्वत्था अश्वत्थामविकास पूरमकरा दुर्योधन नाल द गव और ते खदष्टन चांद औरम उछदता